श्रीमद्भागवतं पञ्चमस्कन्धः अद तृतीयोऽध्यायः अद 12வது श्लोकम् अद कदञ्चित् स्खलन शुद्वदन जुम्बन दुरवस्नादिषु विवसानां न स्मरणाय ज्वरणमरणदशायामपि शकल कश्मल निरसनानि तव गुण कृतनामधेयानि वचन गोचराणि भवन्तु किञ्चायं राजर्षिर् अबध्यकाम प्रजां भवादृशीमाशासान ईश्वरम् आशिषां स्वर्ग अभवर्गयोरपि भवन्तम् उपधावति प्रजायाम् अर्थप्रत्ययो धनदमिवादन बलीकरणम् को वा इह ते अपराजितो अपराजितया मायया नवशित पदव्या नावृत मतिः विषय विशरया नावृत प्रकृतिर् अनुभाषित महच्चरणक यतुह वाव तव पुनरत प्रकर्तरिक समाहूतस्तत्रादतीयां मन्दानां नस्तत्येयत् देवहेलनं देवदेवार्हसि साम्येन सर्वान् प्रतिबोढुम् अविदुषाम् श्रीशुकोवाच इति निगतेनाभीष्टूयमानो भगवानानिभिषर्षभो वर्षधरापि वाति धाभि वन्दितचरण सदयमितमाक श्रीभगवान् उवाच अहो पताकमृषयो भवद्भिर्विततकीर्भिर्वरमशुलभम् अपि याचितो यदमुष्यात्मजो मया सदृशो भूयातिथि ममागमे वापि रूप कैवल्यादतापि ब्रह्मवादो न मृषा भवितुमर्हति ममैव हि मुखं यद्विजदेवकुलं तत आग्नेत्रियेष अंश कलयाव दर्श्याम् आत्मतुल्यम् अनुपलपमानक श्रीशुकोवाच इति निशामयन्त्या मेरुदेव्याः पतिम् अपितायान्धर्तते भगवान् वर्गेशे तस्मिन्नेव विष्णुदत्त भगवान् परमर्षिभिः प्रसादितो नापेः प्रियचिकीर्षया ततवरोधायने मेरुदेव्यां धर्मान्धसयुतो कामो वादरसानानां श्रमाणां ऋषीणां मूर्ध्वमन्दिनां शुक्लया धनुव अवददार इति श्रीमद्भागवतमहापुराणे पञ्चमस्कन्धे नाभीचरिते ऋषभावतारो नाम तृतीयोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्द सद्गुरुनाथ महाराज के जय।